अस्तु अन्यः मङ्गलाचरणं कुर्मः। ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः नमः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे चतुस्सप्ततितमः पाठः गतपाठः प्रवृत्तः आम्। अस्मिन् पाठे तावत् तत्र सर्वादौ वयं सूत्रं पठितवन्तः राजनीयुधिक्रियः इति। तस्य अर्थः दृष्टः यत् राजन् इति उपपदे युधधातोः क्रियधातोः च क्वनिप् इति प्रत्ययः भवति इति। युधधातुः च अत्र अन्तर्भावितरणे अर्थः इति पठितं। राजानं योधितवान् राजयुद्धः इति रूपं साधितं। पुनश्च राजानं कृतवान् इत्यर्थे राजकृत्वा इति च रूपं साधितं। राजकृत्वा कदाचित् एवं भ्रमः जायते, राजकृत्वा कथम् अत्र क्त्वा इति प्रत्ययः स्यात् वा इति चेत् तथा न। अत्र क्वनि प्रत्ययः अस्ति, नकारान्तश्च शब्दः। राजकृत्वा राजकृत्वानौ राजकृत्वानः इत्येवं रूपाणि अत्र अवगन्तव्यानि। ततः सहे च इति सूत्रम् अस्माभिः पठितं। सः इति उपपदे भूतकाले तत्र युधधातोः क्रियधातोः च क्वनि प्रत्ययः भवति इति पठितं। किञ्च कर्मणि एतस्य अत्र निवृत्तिः जायते इत्युक्तं। सः युद्ध्वा सः कृत्वा इति रूपद्वयम् अत्र साधितम् अस्माभिः। ततः अग्रे सूत्रम् अस्माभिः पठितं सप्तम्यां जनेर्डः इति। सप्तम्यन्ते उपपदे तत्र जनधातोः डप्रत्ययो भवति इति अस्य भूतार्थः अपि अत्र युक्तः भवति इति। तत्र सरसि जातं सरसिजं सप्तम्यः अलुक् अपि अत्र दृष्टः। किञ्च मन्दुरायां जातः मन्दुरजः अत्र च ज्ञापो संज्ञाछन्दसोर्बहुलम् इत्यनेन ह्रस्वः अपि दृष्टः। मन्दुरा इत्येतस्य मन्दुरजः इति जातम्। तदनन्तरम् अस्माभिः सूत्रं पठितं पञ्चम्याम जातौ इति। तस्य अर्थः दृष्टः यत् जातिशब्दवर्जिते पञ्चम्यन्ते उपपदे जनधातोः डप्रत्ययः भवति इति। संस्काराज्जातः संस्कारजः, अदृष्टाज्जातः अदृष्टजः इति उदाहरणं तत्र साधितम् इति। एतावन्ति सूत्राणि गते पाठे अस्माभिः पठितानि। एषः चतुस्सप्ततितमः पाठः आसीत्। अधुना तावत् पञ्चसप्ततितमः पाठः अस्माकं क्रमे अग्रे आरब्धः भवति। तत्र सूत्रम् अग्रिमम् अस्ति। गतपाठे विषयाः स्पष्टाः खलु मान्यः? आं महोदय, स्पष्टः अस्तु। अस्ति। अग्रे सूत्रं भवति उपसर्गे च संज्ञायाम् इति। तर्हि तत्र उपसर्गे इति सप्तम्यन्तं भवति, च इति अव्ययितं भवति, संज्ञायाम् इति सप्तम्यन्तं भवति। अत्र धातोः प्रत्ययः परश्च भूते ते अधिकाराः अनुवर्तन्ते। किञ्च सप्तम्यां जने डः इत्यतः जनेः इत्यनुवर्तते डः इति च। नाम समग्रं सूत्रं सप्तम्यां जने डः इति अत्र अनुवर्तते। ततः सूत्रस्य अर्थः भवति यत् उपसर्गभूते उपपदे अथवा उपसर्गरूपे उपपदे भूतकाले जनधातोः डप्रत्ययो भवति संज्ञार्थे गम्यमाने इति। तर्हि तत् अत्र रूपं साधनीयमस्ति प्रजा।
प्रजा स्यात् सन्ततौ जने अमरकोशस्य प्रायः एषा पङ्क्तिः अस्ति। नाम सन्तत्यर्थे अपि च जनार्थे प्रजा इति शब्दः प्रयुज्यते। तर्हि अत्र प्र उपसर्गपूर्वकात् प्र उपसर्गे उपपदे जनधातोः डप् प्रत्ययः। ततः डित्तो सामर्थ्यात् भस्यापि टेर्लोपः इति न्यायेन टेः इति सूत्रेण जन् इत्यत्र विद्यमानस्य अन् इति एतावतः भागस्य लोपः भवति। प्रज प्रज टाप् भवति प्रजा। प्रजा प्रजे प्रजाः इत्येवं रूपाणि भवन्ति इति अत्र विशेषः। तर्हि स्पष्टं मन्यः। एकस्य शब्दस्य कृते एव एतत् सूत्रं किल प्रजा हा, इत्यस्य। ओ एवं वा, अस्तु। अन्यापि काचित् संज्ञा यदि अस्ति तदर्थं काशिका एकवारं द्रष्टुं शक्यते यदि उदाहरणान्तराणि तत्र स्युः। अन्यापि यदि काचित् संज्ञा भवति तदापि कदाचित् उदाहरणानुरूपं लक्ष्यानुरोधेन प्रजा इत्युक्ते तत्र सन्ततिः जनः। जनाः तु सामान्य अर्थः किल महोदय। प्रजाः इत्येव अस्ति। न, परन्तु प्रजाः तु सामान्य अर्थः। तदेव जनानां हा हा। कृते अपि प्रजा इति संज्ञा प्रयुज्यते इति भावः। ओ एवं। परन्तु तत्र अस्तु, प्र उपसर्गः जन् धातु अस्तु, सर्गे च संज्ञा, परन्तु संज्ञा कुत्र अस्ति, संज्ञा विषये प्रजा कुत्र इति अस्ति। इत्येव संज्ञा। ओ एवं वा, अस्तु। हा। हा। जन् धातु आविर्भावे अस्ति वा, तत्र जन् धातु अर्थे किम् अस्ति, जन् आविर्भावः जनी वा। प्रादुर्भावे प्रादुर्भावे, अस्तु। अस्तु अस्तु महोदय। तथा अस्ति। हम्म। अग्रे सूत्रमस्ति अनौ कर्मणि इति। अनौ इति सप्तम्यन्तम् अस्ति, कर्मणि इत्यपि सप्तम्यन्तम् अस्ति। सप्तम्यां जनेरडः इत्यनुवर्तते, प्रत्ययः परश्च धातोः भूते एते च अधिकाराः अनुवर्तन्ते। सूत्रस्य अर्थः अनुपूर्वात् जनेः अनुपसर्गपूर्वकात् जनधातोः कर्मण्युपपदे कर्मभूते उपपदे डप् प्रत्ययः भवति इति। कर्मणि इति ग्रहणसामर्थ्यात् अयमर्थः लब्धः कर्मणि उपपदे। उदाह्रियते पुमांसम् अनुरुध्य जाता पुमनुजा इत्यस्ति। तर्हि अत्र पुमांसम् इति कर्मरूपम् उपपदम् अस्ति। अतः एतादृशकर्मणि उपपदे अनु उपसर्गपूर्वकात् जनधातोः डप् प्रत्ययः भवति। पुमांसम् इत्यत्र पुंस इति शब्दः भवति। पुमस पुंस। ततः पुंस अनु जन ड टिलोपादिकं पूर्वदेव पुंस अनुज संयोगान्तस्य लोपः इत्यनेन पुंस इत्यत्र विद्यमानस्य सकारस्य लोपः भवति। पुम् अनुज पुमनुज अजादितष्टाप् इत्यनेन टापि पुमनुजा इति जायते। तर्हि पुमांसम् अनुरुध्य जाता नाम कोऽर्थः नाम आदौ पुरुषः उत्पन्नः तदनन्तरम् एषा उत्पन्ना या कापि सा पुमनुजा भवति। यथा परिवारे कदाचित् भवति कश्चन आदौ पुरुषः उत्पद्यते नाम बालकः तदनन्तरं बालिका उत्पद्यते। तस्मात् पश्चात् सा यदि जाता अस्ति तदनन्तरं तादृशविवक्षायाम् अत्र कर्मण्युपपदे डप् प्रत्ययः भवति पुमनुजा इत्युच्यते। यदि विपरीतमस्ति महोदय, किं विपरीतम्? इत्युक्ते बालिका प्रथममस्ति, तस्मात् पुरुषः अस्ति, तदपि भवति वा। तथा चेत् तर्हि तु स्त्र्यनुजः इति वक्तव्यम्। अस्तु अस्तु महोदय। स्त्रीमनुरुध्य जातः हाँ स्त्र्यनुजः। हाँ। पश्यामः काशिकाकारः कथम् अन्यदपि उदाहरति वा।
पुमन् एतेन पुल्लिङ्गे उदाहृतमस्ति पश्यन्तु। स्त्री अनुजा इति तत् स्त्री अनुजः इति लिखितं किल न न स्त्री न न, तेन तेन अस्ति अस्ति खलु स्त्रिय। स्त्री अनुजा अस्ति तर्हि अस्तु मया कल्पनया यदुक्तं तत् सम्यक् एव अस्ति। सम्यक् अस्ति अस्तु स्त्रीम् अनुरुध्य जातः न हाँ हाँ पुंसमनुजातः पुमनुजः स्त्रीमनुजातः स्त्र्यनुजः हाँ सत्यं बालिकानुजः सत्यं महिलानुजः सत्यं कन्यानुजः इति सम्भवति। अस्मिन् सूत्रे अयमेव विशेषः। अग्रे गच्छामः। आं महोदय एकं सूत्रम् इतोपि हा, कुर्मः अग्रे सूत्रमस्ति तत्र अन्येष्वपि दृश्यते इति। हम्म, अन्येषु सप्तम्यन्तं भवति, अपि अव्ययं भवति, दृश्यते इति क्रियापदं भवति। आम् सप्तम्यां जनेरडः इत्यतः जनेरडः इत्यनुवर्तते। भूते धातोः प्रत्ययः परश्चेति च अधिकाराः सन्ति अत्र सम्बद्धाः। अन्येषु अपि उपपदेषु जनेर्डः स्यात्, नाम यानि यानि उपपदानि इतः परम् उक्तानि जनधातोः, यथा अनु इति उक्तम्, उपसर्गः इत्युक्तम्, पञ्चम्यन्तम् इत्युक्तम्, सप्तम्यन्तम् इत्युक्तम्, सम्यक्। एतानि यानि उपपदानि उक्तानि, एतानि उपपदानि विहाय अन्यानि अपि कानिचन उपपदानि लक्ष्यानुरोधेन भवन्ति, तेषु उपपदेषु सत्सु अपि जनेः डप् प्रत्ययो भवति इति भावः सूत्रस्य, अथवा अयमर्थः सूत्रस्य। तर्हि उदाह्रियत अजः, न जातः अजः। हम्म? तर्हि नञ् इति उपपदे जनधातो डप् प्रत्ययः न लोपो नयः इत्यनेन नयः नकारस्य लोपः भवति। अज अज अजः इति ईश्वरस्य नाम भवति अजः। महोदय ईश्वरः अज अजः इति प्राणिविशेषः अपि अस्ति किल सोऽपि तत् कथं भवति तत् कथं भवति अजः तत्र इति गोट् इति अस्ति किल सोऽपि अर्थः अस्ति। तस्मिन् अर्थे यद्यपि प्रकृतिप्रत्ययः एवमेव स्वीक्रियते, अपि च तत्र अज इति कश्चन धातुरपि अस्ति भिन्नः, क्षेपार्थकः। अजति अजतः अजन्ति। अतः यः सम्यक्तया शृङ्गेण ताडयित्वा क्षिपति जानामि तत्र अधुना एव स्फुरितं तत्र सः अजः अजः। पश्यतु अज इति धातुः अस्ति प्रायः एकक्षणम्। गत्यर्थकः वा क्षेपणार्थकः? हा, अजगतिक्षेपणयोः। ओ एवं वा अस्तु सम्यक्। तत्र तु एवं रीत्या, परन्तु हाँ हाँ अत्र यद् तु जन् धातु अस्ति अत्र तु अजः धातु अस्ति वा यत्र यद् वयं वदन्तः स्मः तत्र तु तस्य तु अर्थः ब्रह्मा विष्णुः शिवः हाँ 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 अथवा अस्तु क्षेत्रज्ञः इति अस्ति। अतः गोठ बकरा इत्यर्थे तु अज धातु द्वारा अच् प्रत्ययः कश्चन करणीयः, तावत् तथा साधने। अस्तु अस्तु अवगतम् अस्तु अत एव ते वदन्ति यवनाः, भोः नमाज इति शब्दः तु संस्कृतशब्दः एव अस्ति इति। कथम् यतः एषः एतत् नमः नाम नमनक्रिया अस्ति कस्य पुरतः? अजस्य पुरतः। अजः नाम ईश्वरः नमाज ओ नमः अतः अजः अस्ति अस्तु एवं वा इति किमपि जल्पन्ति तथा वदन्ति। अस्तु। तर्हि अजः, अजः इति तु वेदेऽपि प्रयोगः अस्ति ईश्वरार्थे, अतः एवम् अजः इति सिद्ध्यति। परन्तु कोशे तु अब्दे मध्ये किं दत्तं नैजण्ड मेढा मेढा
बकरा इति अपि दत्तं, परन्तु जन् धातुतः एव दत्तं महोदय, अज् धातुतः न दत्तम्। तर्हि न ज्ञायते कदाचित् यदि तस्य सा विवक्षा तर्हि कदाचित् मेषः, प्रकृति हा, अजः इति तु नै जन् अन्येषु अपि दृश्यते इति कर्तरि डै उपपदसमासः इति तद् यदि उक्तं। तथा तस्य विवक्षा चल् शब्दकल्पद्रुमः, आम् सत्यम्। कल्पद्रुमे अस्ति वा तथा न हा, खलु। मेषः इति दत्तं यदि तस्मिन्। तथा विवक्षा तर्हि कदाचित् प्रत्यययोः अर्थः पदार्थं नानुसरति इत्यपि अस्ति। एवम्। यतः यः अस्ति अजः सः तु कथं न जातः इति उच्यते, सः तु जायते म्रियते अपि खलु, न वा। न अतः न सत्यम् अस्ति कदाचित् तदेव। प्रकृतिप्रत्ययार्थः द्रव्यं नापि अनुसरति इत्यपि अस्ति, तथापि तत्र प्रकृतिप्रत्ययविभागः क्रियते तावदेव। तथा वा तत्र समन्वयनं करणीयम्। तत्र हा, अस्ति प्रायः छागः इत्यर्थः अपि अस्ति। जन्मरहिते वाच्यलिङ्गः छादः इति मे गिदिनि इति अस्ति। तत्र मम दृष्टौ एवं समन्वयनं करणीयं, यत्र व्युत्पत्त्यर्थः तत्र प्रकृतिप्रत्ययार्थः तत्र न समन्वयति तावदेव। अस्तु महोदय, अग्रे। द्विजो ब्राह्मणः, द्विजः इति रूपं साध्यते। तर्हि अत्र द्विः जातः इति विगृह्यते। किं कथयति एषः, द्विर्जातः इत्यर्थः। क्षम्यताम्। द्विर्जातः इत्यर्थः मातुर्यदग्रे जायन्ते द्वितीयं मौञ्जिबन्धनात् इत्यादि स्मृतिर्भावः। द्विः जातः नाम अत्र द्विः इत्यर्थे द्विशब्दः प्रयुज्यते। वस्तुतः द्विः इत्यत्र तु कः शब्दः, द्विस् शब्दः अस्ति। कः शब्दः अस्ति, द्विस्। तस्य सस्यरुत्वविसर्गादिकं कृत्वा द्विः नाम वारद्वयं, त्रिः वारत्रयं, चतुः वारचतुष्टयम्। अतः द्विः इत्यर्थे द्वि इति शब्दः समासे प्रयुज्यते। अतः द्वि इति उपपदे जनधातोः डप् प्रत्यये द्विज इति शब्दः अपि सिद्धः भवति इति भावः। ब्राह्मणादि एतस्य ब्राह्मणादिकस्य विशेषणं तद्भवति द्विज नाम द्विज, यस्य वारद्वयं जन्म भवति। अत्र पश्यन्तु, मातुः यदग्रे जायन्ते द्वितीयं मौञ्जिबन्धनात् नाम एकवारं तु मातुः सकाशात् जन्म स्वीक्रियते, द्वितीयवारं यदा मौञ्जीबन्धनं भवति, मौञ्जी नाम तद् विशेषः। उपनयनसंस्कारे काचित् परम्परा अस्ति। ब्रह्मचारिणां मौञ्जीबन्धनं नाम कटिभागे एकं विशिष्टं सूत्रं बध्यते उपवीतधारणवेलाय। ब्राह्मणाः क्षत्रियाः वैश्याश्च तेषां द्विज इति संख्या यज्ञोपवीताधिकारत्वात्। अतः प्रकृते तदा तस्य द्वितीयं जन्म भवति। सरलतया वक्तव्यं चेत् यदा आचार्यस्य सविधे माणवकः गच्छति उपनयनसंस्कारोत्तरं विद्याग्रहणाय तदा तस्य अपरं जन्म जायते। अतः द्विजः इत्युच्यते इति भावः। स्पष्टम्। आं महोदय, स्पष्टमस्ति। ब्राह्मणजः, ब्राह्मणात् जातः ब्राह्मणजः, एवं तत्र वक्तव्यम्। किमपि नास्ति, पञ्चम्यन्ते ब्राह्मणात् इति उपपदे जनधातोः डप् प्रत्यये अन्येष्वपि दृश्यते तेन ब्राह्मणजः इति भवति। ड प्रत्ययस्य योजनं तत्र किमर्थं कृतं महोदय? तत्र किमपि विशेषं? तिलोपार्थं, जन् इत्यत्र टि अन्न इति टि अस्ति खलु। ओ, तत्र सूत्रं किमस्ति, टेः इति भवति वा? केन परन्तु डित्तु सामर्थ्यात् अवस्यापि टेर्लोपः इति न्यायेन। ओ, भस्य विनापि, भसंज्ञा विनापि तत्र टी आम्, लोपः जायते अन्यथा इति डित्करणं कारणात्। व्यर्थं स्यात्। हा हा हा, अस्तु अस्तु। टेः सूत्रत्रयम् अस्ति किल महोदय, टेः इति द्वयम् अस्ति।
ओके, एकं तु भस्य इत्यनेन लोपः एकम् जायते। इष्ठे मे यस्सु परतः डिलोपं करोति। एकवारं दर्शयति वा महोदय? हा, पश्यन्तु। ते हा, तत्र 6-4 षष्ठाध्याये चतुर्थपादे। एवमस्ति। एकं तु करोति डिति भस् प्रत्ययपरतः लोपम्। भस्य टेः डिति लोपः, आ, भस्संज्ञायाः अपरं भस्य। करोति इष्ठे मे यस्सु, नाम इष्ठन् प्रत्ययपरतः इमनिच् प्रत्ययपरतः इयसुन् प्रत्ययपरतः च भस्य टेर् लोपः भवति। हा, परन्तु डित्करणं कथम् उक्तं तत्र? भस्य इत्येव तत्र तु लिखितं किल? अनुवृत्त्या आगच्छति खलु। न परन्तु अस्मिन् सूत्रे तु अनुवृत्तिः अस्ति डिति कुतः तिविंशतेर्डिति इत्यतः। अस्तु, द्वितीयं परन्तु यत् सूत्रमस्ति तत्र डिति इति न आयाति। हा, परन्तु भस्य इति लिखितं किल, भस्य इति अस्ति किल महोदय, तत्र द्वयोः तद् सूत्र। भाधिकारे अस्ति खलु एतदुभयमपि। एतत् हम्म, पश्यन्तु, षष्ठाध्यायस्य चतुर्थः पादः सत्यं। भाधिकारः भस्य इति अधिकारः हम्म, एव अस्ति। सत्यम्। एतदपि तत्रैव अस्ति किञ्चित् अग्रे। अतः अस्तु, सूत्रद्वयस्य कृते अपि भसंज्ञकमपेक्षितम्। परन्तु डित्करणं तु भस्य इत्यस्य अपवादेन भवति वा? न न, तथा नास्ति विषयः। डित्करणस्य भस्य इत्यनेन सह उत्सर्गापवादत्वं न चिन्तनीयम्। परन्तु भस्य। सूत्रद्वयस्य कृते अपि हम्म, भसंज्ञायाः अपेक्षा अस्ति, अस्तु। परन्तु परनिमित्तं भिन्नम् अस्ति द्वयस्यापि। प्रथमस्य सूत्रस्य कृते परतः अपेक्षितः कश्चन डित् प्रत्ययः, द्वितीयस्य सूत्रस्य कृते परतः अपेक्षितः इष्ठन् इम्निच् अथवा इयसुन् प्रत्ययः, तावदेव। अतः एतेषु परतः पूर्वस्य भसंज्ञा तु द्वयोः कृते अपि अपेक्षिता अस्ति। परन्तु अत्र तु भसंज्ञा नास्ति किल, तत्र द्विजः तदेव ब्राह्म। डित्करणं कृतं खलु तत्र डप् प्रत्ययस्य। कुत्र? तम्यां जनेर्। जनेर्डः इत्यादिभिः अथवा अन्येष्वपि दृश्यते इत्यादिभिः सूत्रैः। हम्म, तद् डित्करणं तु व्यर्थं स्यात्, यतः सः कृत् प्रत्ययः अस्ति। कृत् प्रत्यये परतः तु भसंज्ञा कदापि न भवति, यतः सः स्वादिः नास्ति। सत्यम्। अतः डित्करणं व्यर्थं स्यात्। अतः तत्र डित्तु सामर्थ्यात् अभस्यापि टेर्लोपः इति न्यायः तत्र डित्करणेन ज्ञाप्यते सूत्रकारेण इत्यस्ति विषयः। अस्तु अस्तु, एषः विषयः पूर्वमपि चर्चितः प्रायः अधुना गतपाठे अपि चर्चितः अस्ति। पुनः आम् आम्। आम् आम्, भूधातोः अथवा कुत्रापि भूधातोः एव न, सत्यम्, सर्वेषां अधुना धातूनां स्मरणे आगतम् लुट् अस्ति। लकारे एषः विचारः चर्च्यते। आम् आम्, स्मरणे आगतम्, समीचीनं, धन्यवादः। अस्तु, ब्राह्मणजः इति जायते। ततः अग्रे उच्यते अपि शब्दः सर्वोपाधि व्यभिचारार्थः इति। अपि यः शब्दः अस्ति कुत्र सूत्रे अन्येष्वपि दृश्यते, सः सर्वेषामपि उपाधीनां व्यभिचारार्थः नाम अवरोधार्थः इति। व्यभिचारो नाम अवरोधः, सरलतया वदामि चेत् अन्येष्वपि दृश्यते, नाम अन्येषु उपपदेषु सत्सु अपि दृश्यते इति खलु उच्यते। ततः परन्तु धातुः तु कः? जनधातुः एव स्वीकृतः। अथ अत्र अपिग्रहणसामर्थ्यात् जनधातोः भिन्नः यदि कश्चन धातुः तस्मादपि डप् प्रत्ययः भवति इति। एतदर्थम् अपि शब्दः प्रयुक्तः।
पुनः वदतु महोदय, तत्र अन्तिमं वाक्यम् एकवारं वदतु। अन्येष अपि शब्दः सर्वोपाधिव्यभिचारार्थः। नाम तत्र अपि शब्देन तत्र ये नियमाः एतावता जनधातोः डप् प्रत्ययविधाने उक्ताः, तेषां सर्वेषामपि नियमानाम्, उपाधीनां नियमः, निमित्तानि प्रकृते तेषां व्यभिचारार्थः, नाम तेषां भङ्गार्थः। तेन धात्वन्तरादपि, नाम जनधातोः एव डप् प्रत्ययः इति न, धात्वन्तरादपि नाम जनधातोः अपेक्षया अन्यः धातुः अपि स्वीकर्तुं शक्यते। कारकान्तरेष्वपि एतावता यानि यानि कारकाणि पूर्वसूत्रैः उक्तानि तान्येव भवेयुः इति न। क्वचित् कर्म उक्तं, क्वचित् अनु उक्तं, क्वचित् उपसर्गः उक्तः इत्यादिकम्। अतः विभिन्नानि कारकाणि अपि यदि उपपदभूतानि भवन्ति क्वचित्, तदा तादृशस्थितावपि क्वचित् डप् प्रत्ययः अस्ति। एतदर्थमपि शब्दः पठितः। उदाहरणाय परितः खाता परीक्षा। अत्र परितः नाम सराउण्डिङ्ग् इत्यर्थे परि इति शब्दे उपपदे अथवा उपसर्गे उपपदे खन धातोः अपि डप् प्रत्ययः भवति। परि खन् ड टिलोपः परिख टाप् परिखा। दुर्गं परितः एकम् एवं आयताकारम् एकम् अथवा गोलाकारम् एकम् अधः अगाधरूपेण खातं भवति। शत्रवः यथा न प्रविशेयुः, सा परिखा इति भवति। अतः यानि उपपदानि अथवा यः धातुः एतावता उक्तः, जनधातुः उक्तः, तानि तानि उपपदानि उक्तानि, तेष्वेव जनधातोः डप् प्रत्ययः इत्युक्तम्। पुनः उक्तम् अन्येष्वपि, नाम अन्येष्वपि उपपदेषु इत्युक्तम्। तर्हि अन्यानि उपपदानि कानि? तत्र किं कारकं स्यात्? कर्म स्यात् वा? यथा अत्र ब्राह्मणजः इत्यत्र ब्राह्मणात् इति पञ्चमी स्वीकृता। तर्हि ते नियमाः अत्र भङ्गाः भवन्ति, तेषां व्यभिचारः भवति। अतः यानि यानि उपपदानि अथवा यानि यानि कारकाणि उपपदेषु भवन्ति इति परिगणितम् एतावता, तद्भिन्नानि कारकाणि अपि भवितुमर्हन्ति लक्ष्यानुरोधेन। किञ्च जनधातुरेव अपेक्षितः इति नास्ति, जनधातोः भिन्नः खन् इत्यादि धातुः अपि तत्र स्वीकर्तुं शक्यते परीक्षा इत्यादीनां रूपाणां साधनाय। एतावान् सिद्धान्तः सूत्रकारेण अपि ग्रहणेन ज्ञाप्यते इति भावः अस्ति मम। महोदय, परन्तु अन्येषु इति उक्तत्वात् तत्र समीचीनमस्ति किल? अपि इति वदनेन अपि वदने तत्र आवश्यकता का अस्ति हाँ तत् माम् अस्ति आवश्यकता, अन्यथा हम्म। जनधातुः एव डप् प्रत्ययः स्यात्, खन धातुः न स्यात्। ओ, अनुवृत्त्या जन् धातु आगच्छति इति आम् आम् कारणात्। आम्। अस्तु अस्तु। जन् धातु कृते एव उपपदसमासः भवति, अन्येषु न भवति इति। हम्म, खाता अस्तु। अस्तु। तथा अस्ति अस्तु, अवगतम्। एव। तर्हि तत्तावत् निष्ठा इति अग्रिमे पाठे पठिष्यामः। एतावता कश्चन प्रश्नः भवतां यदि अस्ति तर्हि उपस्थापितुं शक्यते। अद्यतने कक्षा पञ्चसप्ततिः कक्षा अस्ति किल? आम्, पञ्चसप्ततितमी कक्षा अस्ति, अद्यतनकक्षा। तमी कक्षा अस्ति। अस्तु। तर्हि मङ्गलं कुर्मः। ॐ विश्वानि देवसवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवन्तोऽष्टूयमानोऽप्यगुणो विभ्रविजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः।
नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदाय कर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवं च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य अस्य 31 एष पाठः अस्माकं क्रमे सम्पन्नतामगात्। अग्रिमकक्षायाम् अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। 75तमः पाठः सम्पन्नतामगात्। आम् सम्यक् मन्ये, नमो नमः।